गणपतिकं नमामहे कविं कवेन श्रवस्तवम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नो देवस्य दशादनम् श्रीमहागणाधिपतये नमो नमः अनादेवे सरस्वते वाचे भर्वाचने भते तेना पवित्रयवतो ऐनं सरस्वते नमः गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः श्रीगुरुभ्यो नमः हरिः ओम् ओं नमो भगवते रुद्राय ओं नमस्ते रुद्रमल्यपदोदैषवे नमः नमस्ते हस्तधन्वने बाहुभ्यामुदते नमः या चैतस्यवदमः शिवं भवोपदे तनुः शिवाः सर्व्याय तमदया नो रुद्रन्दयाः या ते रुद्रजभातनो रघोधापः पगासनि तया नष्टनभाषन्तमया गिरिशन्ताभिजागसि या विषङ्गिरिशन्ताहस्ते भविर्यस्तभे शिवाङ्गिरित्रसाङ्गुरभायगुंसे पुरुषं जगतो शिवेन वचसा त्वाह गिरिशाश्चः वधामसि यथा नः सर्वविद्यविदयष्टकुसुमनाः ततो अध्यभवतरतिमद्याः परमो देव्याभिषको अहेमस्य सर्वास्तयातु धान्यः असौ यस्ताम्रो अर्णवत भभ्रश्वमङ्गलः एते भागं रुद्राभिता दिक्षत्रदा सहस्रशो वैशाखं हेडहेमहे असंज्ञा भजत्पतिनीलग्रे भाविलाहितः उदैनं गोपाद्रशन्नदहार्यः उदैनं विश्वाभूतानि सदृष्टोर्णयादिनः नमो हस्तनीलग्रेभाय सहस्राक्षाय मीडुषे अधो ये अग्निहस्वाहंसेभ्यो नमः प्रपञ्चधन्वनत्वमवयोरात्मयोभ्याम् हस्त्रैषभत्पराता भगवो मम अवदत्य धनस्वकं सहस्राक्षते श्रुते निषेव्य सल्यानां मुखा शिवो नः सुमना भव वेद्यन्धनस्य भक्तिनो विशल्यो भानभागं नता अनेशन्नश्चेषमहापुरुष्य निषङ्गतिः याते तुर्मेडुष्टमहस्ते भवोपदे तनुः त्वयास्मान् विश्वधर्ममहिष्मया परिध्वज नमस्ते हस्तायुधाय नाददाय दृष्टवे उभाभ्यामुदते नमो बाहुभ्यां तमदन्धने परधे तन्धनो हेतिरस्मान् प्रणक्तु विश्वतः अधो यैषदिस्तभारे हस्तन्निदेहितम् नमस्ते हस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय सुवरान्धकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमहादेवाय नमः नमो हिरण्यमाहवे शेरान्ये दिशान्तिपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमस्तुल्यराय कृषेपते पतीनां पतये नमो नमो बभ्रुषाय व्याधिरेण्यानां पतये नमो नमो हरिकेशायोपवेदिने पुष्टानां पतये नमो नमो भवत्सहेत्ये जगतां पतये नमो नमो रुद्रायादिदाविने क्षेत्राणां पतये नमो नमः सोदाय ध्यायमनानां पतये नमो नमः रोहिताय तपतये वृक्षाणां पतये नमो नमः मन्त्रिणे वाणिज्याय वृक्षाणां पतये नमो नमः भवन्तये वारिवस्कृता औषधीनां पतये नमो नमः उच्चैर्घोषाय ग्रन्थयते पतये नमो नमः कृष्णवेद यथावधे तत्त्वनां पतये नमः नमः सहमानाय व्याधिनां व्याधिनीनां पतये नमो नमः खगोभाय निषङ्गणे स्तेनानां पतये नमो नमः निषङ्गणे षदमधे तस्कराणां पतये नमो नमो मञ्जधे परिमञ्जधे स्थायूनां पतये नमो नमो निचेरभे पर्जरा यारण्यानां पतये नमो नमः सृगाविभ्यो जनाकन्दभ्यो पुष्टधां पतये नमो नमः समभ्यानभ्यन्दरभ्य प्रकृन्दानां पतये नमो नमः विष्णुजने गिरजराय मृञ्जानां पतये नमो नमः ईशमध्याधन्भाविभ्यस्तवो नमो नमः तन्भानेभ्यः प्रतिदधानेभ्यस्तवो नमो नमो आयत्तभ्यो विसृजभ्यस्तवो नमो नमो सज्जाविभ्यस्तवो नमो नमः आसीनेभ्यस्तवो नमो नमः स्वभ्यो जाग्रभ्यस्तवो नमो नमः
देवेभ्यो तावभ्यस्तवो नमो नमः सभाभ्यस्तभावभ्यस्तवो नमो नमो स्वेभ्यो हस्तवभ्यस्तवो नमः नमः याजनेभ्यो देवेभ्यस्तवो नमो नमः पुगणाभ्यस्तवो नमो नमो वृषेभ्यो वृषभभ्यस्तवो नमो नमो प्राणेभ्यो प्राणभ्यस्तवो नमो नमो गणेभ्यो गणपतिभ्यस्तवो नमो नमो विश्वरोहमेभ्यस्तवो नमो नमो महाभ्यः शृण्वगेभ्यस्तवो नमो नमो रथेभ्यो रथेभ्यस्तवो नमो नमो रथेभ्यः रथेभ्यस्तवो नमो नमस्तेनाभ्यः सेनाभ्यस्तवो नमो नमः क्षत्रभ्यस्तकरहेतभ्यस्तवो नमो नमः क्षत्रभ्यस्तकारेभ्यस्तवो नमो नमः कुलारेभ्यः कर्मारेभ्यस्तवो नमो नमो बुद्धेभ्यो निषादेभ्यस्तवो नमो नमो ऋषिगुभ्यो दण्डगुभ्यस्तवो नमो नमः मृगेभ्यस्तवो नमो नमः स्वभ्यस्तवभ्यस्तवो नमः नमो भवाय च रुद्राय च नमः सर्वाय च नमः नमो नीलग्रीवाय च श्रीगन्धाय च नमः वर्धने च युक्तकेशाय च नमः सहस्राक्षाय च शरदत्मने च नमो गिरिजाय च शिववित्ताय च नीलष्टमाय च शमदे च नमो ह्रस्वाय च वामनाय च भ्रमणे च वृषीये च नमो वृद्धाय च संवृद्धने च नमो गृहाय च प्रथमाय च नमः अचमेय च धिराय च नमः शीघ्रियाय च शीघ्राय च नमो ऊर्म्याय च वस्त्रम्याय च नमः स्वाहदस्याय च देव्याय च नमो श्वेताय च निष्ठाय च नमः पूर्वजाय च परधाय च नमो मध्यमाय च प्रगल्भाय च जगन्याय च बुद्ध्याय च नमः सोऽभ्याय च प्रतिशर्याय च नमो याम्याय च क्षेम्याय च नमो वरवर्याय च रल्याय च नमः ग्रोह्याय च वसाम्याय च नमो मध्याय च कक्षाय च नमः श्रभाय च रजस्रभाय च नमः आशुषेणाय च स्वरधाय च नमः शोधाय च रमेन्द्रनेः च नमो ब्रह्मणेः च वरोधिनेः च नमो निर्गणेः च नमः स्वधाय च नमः च दुन्धभ्याय च हरण्याय च नमो धृष्णवे च प्रधाय च गोदाय च प्रहिताय च नमो शङ्कणेः च शुधमधे च नमस्तेष्णे च भेदायतनेः च नमः स्वाहायुधाय च सुदन्मने च नमः स्मृत्याय च भट्याय च नमः च देव्याय नमः सूध्याय च रस्याय च नमो नाथाय च वैशन्ताय च नमः पूज्याय च भट्याय च नमो वर्ष्याय च वर्ष्याय च मेघाय च विद्युत्याय च नमः इन्द्रियाय च दत्याय च नमो वात्याय च नमो वास्तव्याय च वास्तवाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः सिंहाय च नमो उग्राय च भीमाय च नमो अग्रेवताय च दूरेवताय च नमो हन्त्रे च हीयते च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च योपवे च नमः शङ्कराय च नमस्कराय च नमः शिवाय च शिवतराय च नमस्तेत्याय च पूर्याय च नमः भार्याय च भार्याय च नमः प्रथमाय च उत्तरणाय च नमः आचार्याय च राज्याय च नमः चर्चाय च भेन्याय च नमः सयत्याय च प्रभायाय च नमः हिरण्याय च प्रबध्याय च नमः केन्धराय च क्षयणाय च नमः प्रभञ्जने च पुरस्तये च गोज्याय च रुह्याय च नमः तल्त्याय च केह्याय च नमः काट्याय च नमः भरेष्ठाय च नमो रव्याय च भेष्टाय च नमः पाहंसव्याय सत्याय च आश्वत्याय च हरत्याय च नमो नोत्याय च रप्याय च नमो ऊर्म्याय च नमः पर्ण्याय च वर्णरध्याय च नमो भगवानाय च विघ्नते च नमः हत्यते च प्रज्ञते च नमो मक्खिरेभ्यो देवानागुणदयेभ्यो नमो विक्षेणेभ्यो नमो मजत्प्रत्येभ्यो नमः हतेभ्यो नमः मे मत्तेभ्यः राभे अन्धस्पदे दरिद्रनिरलोहित तेषां पुरुषाणां मेषां पशूनां माभेर्मारोमो येषां कुम्भनमहतो यादर्द्रजवादनो शिवा विस्वाह भेटति शिवारुद्रस्य भेटति तया नो मृणधीमसे यमागं रद्धाय तमशेखवर्धने क्षयद्भेराय प्रवरामहे मतम् यथा समसद्गपदे सदस्पदे विष्णुं नष्टं ग्रामे अस्मिन्ननाहतनं मृढानो रुद्राजनो यस्पदिक्षयद्भेराय नमसा विधेमते यच्छन्दयात्तमनिराय देवता तदस्यामतवरद्रप्रणीतो मानव महात्ममानोर्भकं मानवक्षुन्दमानवक्षुदं मानवपदे पितरं मोहनमानरं क्लयामानस्तनुभोरुद्रधीरिषः मानस्तोकेतरहेमानायुषमानो वशमानो अत्रहेरिषः वीरान्मानो रुद्रभामितो वजीरः धर्मसाविधेमते
आराध्यः भोक्तमतपूर्वशक्ने क्षयद्भेदाय सुमनभस्मयते हस्तो रक्षाजनादशतयः द्रोह्यदहचनकर्मयश्चद्विपरः स्वयत्प्रदङ्गत्तशतं व्यभानमृगणमेवमहात्ममुग्रं मृढाचरचितैरस्रभानो अन्यन्ते हस्तन्निभवन्तसेनाः वर्णोरुद्रस्य दर्पणकवृद्धः शस्वधुर्मतिरघायोः अवस्थिरामकमद्यस्त्वनत्वमेद्भक्तोकायतनयाय मृडयः मेढस्तमशुभतमशिवश्वरः भव परमे वृक्षायुधनिधाय कुरुत्तमधारः चरविनाः कुन्दध्वजाकैः विगतविलाहे नमस्ते हस्तु भगवः यास्ते सहस्रगन्धे तयोन्यमत्तन्यमवन्तताः सहस्रधामाः भवन्तमहेतयः तासामीधानो भगवत्पराः चीनामुखः कृते सहस्राणि सहस्रशोये रुद्रादि भूम्याम् तेषां सहस्रयोजने भजन्मः तन्मसि अस्मन्महच्चन्नवे धरिक्षो भवाहति नीलग्रीभासिनिगण्ढाः सर्वाधाप्यमाचराः नीलग्रीभासिनिगण्ढादिपकुण्डद्रावस्त्रजाः ये वृक्षेषु निस्सुन्दरः नीलग्रीभाविरहिताः ये भूतानामतुपतयो विषयाः चक्रवर्तिनः ये हन्येषुविद्यन्त्यमात्रयः लोपधोजनानो ये पधान्मरक्षयैलप्रदायुतः ये धेष्टानि प्रजनन्ति सृगाबन्धानुषञ्जनः ये तावन्तस्य भूयाकन्दस्य दिशोरध्रामदस्तरे तेषां सहस्रयोजने वदन्मानि सन्वसि नमोऽत्राभ्यो ये पृथिव्यां धरिक्षे ये देवः चामन्नं वाहतः वृषभशवस्तेभ्यो दश प्राहते दश दक्षिणां दश प्रजेते दशोदेते दशोद्वाहत्तेभ्यो नमस्ते नोन्दयं दशेयं दत्त्वायत्तनोहद्वेष्टसम्भोजं भेददामि त्र्यम्बकं यजामहे सुगन्धं पुष्टिवर्धनं उर्वारुकमोदनान्नचोर्वृक्षेमप्रदात् तस्मै रुद्राय नमो हस्तु ओम शान्तिः सधोषधेमावर्धन्तवाङ्गिरः जन्नेर्वाहजेभिरागधम् वाजत्त मे प्रजवत्त मे प्रयदत्त मे प्रजदित्त मे धेदत्त मे कृदत्त मे स्वरत्त मे स्वागत्त मे क्रोधत्त मे धोदत्त मे सबत्त मे प्रामत्त मे पानहत्त मे ज्ञानत्त मे सुत्त मे आदिकञ्ज मे वाक्त मे करत्त मे चक्षत्त मे श्रोत्रञ्ज मे गच्छत्त मे परञ्ज मे बोधत्त मे सहत्त मे आयुत्त मे धरात्त मे आत्मात्त मे तनोत्त मे सर्वत मे वर्मत मे गात्त मे स्थानत मे परोगन्तुज मे शरीराणि च मे ज्येष्ठं च मे आधिपत्यं च मे मन्वत्त मे भावत्त मे मत्त मे अम्बत्त मे जयमाच मे महिमाच मे वरिमाच मे वधिमाच मे वस्वाच मे द्रागुयाच मे वृद्धञ्च मे वृद्धत्त मे सत्यञ्च मे जगश्च मे जनञ्च मे वशिश्च मे तुजश्च मे क्रीडाच मे भवदत्त मे जातञ्च मे जनञ्च मानञ्च मे सूक्तञ्च मे सुकृतञ्च मे विद्धञ्च मे वेद्यञ्च मे बोधञ्च मे भविष्य च मे सुखञ्च मे सुमदञ्च मे अर्थञ्च मे अर्धञ्च मे कृतञ्च मे कृतश्च मे मदश्च मे सुमदश्च मे सञ्च मे यत्त मे प्रियञ्च मे रुगामच्च मे कामच्च मे सौमनच्च मे भद्रञ्च मे त्रयच्च मे वत्सच्च मे युधच्च मे भगच्च मे द्रवणञ्च मे गन्ताच्च मे धर्गाच्च मे क्षमच्च मे कृतच्च मे विश्वञ्च मे महच्च मे संभ्यच्च मे ज्ञात्रञ्च मे सूच्च मे वसुच्च मे सेरञ्च मे लयच्च मे रतञ्च मे अमृतञ्च मे अयक्षञ्च मे रामयच्च मे देवातुश्च मे दीर्घायुत्वञ्च मे नरन्द्रञ्च मे भयञ्च मे सुगञ्च मे तिगनञ्च मे शोधाच मे सुजनञ्च मे ऊर्च मे सुमृताच मे वयच्च मे रजच्च मे कृतञ्च मे मधुच मे सजच्च मे वेदच्च मे वृषच्च मे वृद्धच्च मे जयत्रञ्च मे औद्धज्ञञ्च मे रयच्च मे नायच्च मे पुष्टञ्च मे पुष्टच्च मे प्रभुच मे बहुच मे भूयच्च मे पूर्णञ्च मे पूर्णधरञ्च मे क्षदच्च मे भूयभाच्च मे नञ्च मे कृच्च मे प्रेहयच्च मे यभाच्च मे भाषाच्च मे जलाच्च मे मूढाच्च मे कल्भाच्च मे गोधूमाच्च मे मसुराच्च मे यङ्गवच्च मे नभच्च मे श्यामागाच्च मे धीवाराच्च
अस्मत्तमे अस्मत्तमे वृद्धिघातमे गरयत्तमे परमदात्तमे सगदात्तमे परस्पतयत्तमे गरण्यन्तमे यत्तमे श्रीसंयमे प्रपत्तमे श्यामन्तमे लोहञ्जमे वीरदत्तमवोषधयत्तमे कृष्णमन्यन्तमे कृष्णमन्यन्तमे राम्यास्तमे पथवाहारण्यास्तयज्ञेन कल्पन्ताम् वित्तञ्जमे विद्युत्तमे भूतञ्जमे भूतञ्जमे वशुजमे वशदत्तमे कर्मजमे सिद्धत्तमे आर्धत्तमे वत्तमे विदत्तमे गदत्तमे अग्निस्तमे इन्द्रत्तमे सोमत्तमे इन्द्रत्तमे सवितातमे इन्द्रत्तमे सरस्वतीतमे इन्द्रत्तमे भूषातमे इन्द्रत्तमे बृहत्पतिस्तमे इन्द्रत्तमे मित्रत्तमे इन्द्रत्तमे वरुणस्तमे इन्द्रत्तमे स्वस्थातमे इन्द्रत्तमे दातातमे इन्द्रत्तमे मृगत्तमे इन्द्रत्तमे तस्येहजमे देवा इन्द्रत्तमे पृथिवीतमे इन्द्रत्तमे अन्तरिक्षन्तमे इन्द्रत्तमे धौस्तमे इन्द्रत्तमे दशस्तमे इन्द्रत्तमे मूर्धातमे इन्द्रत्तमे प्रधापतिस्तमे इन्द्रत्तमे अगोधस्तमे रत्नस्तमे धाव्यस्तमे दिवदस्तमे उपागुन्दस्तमे अन्तर्यामस्तमे ऐन्द्रवायमस्तमे मैत्रावरुणस्तमे आस्तुरस्तमे पृथुरस्थानस्तमे शुक्रस्तमे मन्धेतमे आग्रजनस्तमे वस्पधेवस्तमे मरुत्पतीयास्तमे माहेन्द्रस्तमे आदित्यस्तमे सावित्रस्तमे साहस्पतस्तमे ओस्तमे वाहदेवदस्तमे आर्योजनस्तमे यद्मस्तमे परिहरितमे भेदरितमे दृत्यहस्तमे सुदत्तमे तमजास्तमे ग्रावानस्तमे स्वरवत्तमे उपवराहतमे कुशमणितमे द्रोणानसस्तमे वायुव्यान्तमे बोधवत्तमे धौनीयस्तमे आग्नेयस्तमे अवर्धानन्तमे बृहत्तमे सुदत्तमे पुरोणासास्तमे ददास्तमे ममवृदत्तमे स्वभाकारस्तमे अग्नितमे अग्नितमे कर्मत्तमे अर्कस्तमे सूर्यत्तमे प्राणत्तमे त्वमे दत्तमे पृथिवीतमे दिदित्तमे दुदित्तमे धौत्तमे चक्वरेरङ्गलयोदिशत्तमे यज्ञेन कल्पन्ताम् वृक्षमे सामतमे सोमत्तमे दत्तमे धीक्तातमे तपस्यमे तमे वदन्तमे अहोरात्रयोर्वस्य बृहद्रदन्तरेतमे यज्ञेन कल्पन्ताम् गर्भात्तमे वत्सात्तमे त्रयवित्तमे त्रयवेतमे दित्यभात्तमे दित्यवेतमे पञ्चावित्तमे पञ्चावेतमे त्रवत्तमे प्रवत्तात्तमे तुर्यवात्तमे तुर्यवेतमे पत्तवात्तमे पत्तवेतमे क्षातमे वशातमे अशवत्तमे प्रेयतमे अनङ्भान्तमे धेनुष्यमः आयर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पताम् अभानो यज्ञेन कल्पताम् यानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पताम् श्रोत्रं यज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाक् यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् एकादशमे त्रस्तमे पञ्चदशमे सप्तदशमे नवदशमे एकादशदशमे त्रयोदशदशमे पञ्चदशदशमे सप्तदशदशमे नवदशदशमे एकविंशतिदशमे त्रयोविंशतिदशमे पञ्चविंशतिदशमे सप्तविंशतिदशमे नवविंशतिदशमे एकत्रिकविंशतिदशमे त्रयत्रिकविंशतिदशमे चतुर्दशमे चौदशमे षोडशदशमे षोडशदशमे विंशतिदशमे चतुर्विंशतिदशमे एकाविंशतिदशमे द्वात्रिकविंशतिदशमे षट्रिकविंशतिदशमे चत्वारिकविंशतिदशमे चतुश्चत्वारिंशतिदशमे एकादशत्वारिकविंशतिदशमे द्वादशप्रथमश्चाभदशचक्रदशवत्समोऽर्थात् यज्ञान्ताहिनश्च भवनश्च भवनश्च दिवदश्च राजमहर्मणयज्ञने बृहत्तरक्तमधानि सगोषयत्स्वेधेभासोऽहत्तभातप्रदविमातर मधुमनुष्य मधुजनुष्य मधुभक्ष्य मधुमदश्च मधुमदें देवेभ्यो वाचमध्यानकुन्धुस्रोषेण्याः मनुष्येभ्यस्तम् देवा अभन्तु शोभाये पितरो न मदन्तु ॐ शान्तिः सहनावतु सहनवतु सह वीर्यं कर्वावहै ॐ शान्तिः